ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भ्वादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 5,100तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र आदौ तावत् गत्यर्थकेषु तत्र विगतपाठे तिलगतौ इति धातुः यः पठितः तत् तिल्ल इत्येवं रूपेण अपि केचन पठन्ति इति तस्यापि तिल्लति तिल्लतः तिल्लन्ति इत्यादीनि रूपाणि उक्तानि। तदनन्तरं वेल्ऋ चेल्ऋ केल्ऋ खेल्ऋ क्ष्वेल्ऋ वेल्ल चलने इति चलनार्थाः धातवः पठिताः। तदनन्तरं पेल्ऋ फेल्ऋ शेल्ऋ गतौ नाम गत्यर्थकाः इति पठितः। ततः स्खल इति सञ्चलनार्थे पठितः। ततः खलसञ्चये इति पठितः। ततः गल अदने शलगतौ दलविशरणे श्वल आशुगमने खोल्ऋ खोर् प्रतिघाते गतिप्रतिघाते गतिप्रतिघाते। तदनन्तरं धोर् गतिचातुर्ये सर छद्मगतौ क्मर हूर्च्छने अभ्रवभ्र मभ्र चार गत्यर्थाः एते च धातवः पठिताः। तदनन्तरं ष्ठिवु निरसने इति धातौ विचारः प्रचलति। तत्र ष्ठीवति ष्ठीवतः ष्ठीवन्ति नाम तत्र मूले एव ष्ठिवुक्लमुचमांशिति इत्यनेन दीर्घो भवति इत्युक्तम्। अतः ष्ठीवति ष्ठीवतः ष्ठीवन्ति इत्यादीनि रूपाणि भवन्ति इति तत्र उक्तम्। तत्र लिटि कश्चन विशेषः उच्यमानः अस्ति। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। ष्ठिवुक्लं विधि ल्युटि तु शितपरकत्वाभावात् दीर्घाभावे लघूपदगुणः। ष्ठीवनम् इति तु पृषोदरादित्वात् समाधेयम्। गुणाभावः तत्र दीर्घः यः भवति एवं खलु ल्युटि परतः तत्र पृषोदरादित्वात् तत्र दीर्घः वक्तव्यः वस्तुतः। निमित्ताभावे तत्र दीर्घो न भवति नाम लघुपदगुणाभावो न भवति इति भावः। ष्ठीवनम् इत्येव भवति इति लुडन्तः कश्चन विशेषः अत्र उक्तः। तत्र अस्य मूले उक्तं खलु तत्र अस्य द्वितीयो वर्णः थकारः ठकारो वा इति वृत्तिः। तत्र व्याख्यात्र उक्तमासीत् ष्ठिवुधातोः द्वितीयः वर्णः थकारः इत्यर्थः। कृतष्टुत्वस्य निर्देशः इति भावः नाम थकारः भवति तस्य ष्टुनाष्टुः इत्यनेन ठकारः लभ्यते। ततः शोपदेशोऽयम् इत्युक्तं केवलदन्त्यथकारपरकसादित्वात् शोपदेशत्वे अपि न सत्वम् इति एवं खलु केवलदन्त्यथकारपरकसादित्वात् थकारः परतः वर्तते खलु दन्त्योष्ठजम् इति खलु उक्तं तत्र परिगणनसमये। अतः प्रकृते शोपदेशः अस्ति चेदपि धात्वादेशः इत्यनेन सत्वं न भवति इति भावः। सुब्धातु ष्ठिवुति निषेधात् इति तदेव इति इदं यत् परिगणनं पूर्वं कृतमासीत् तत् परिगणनं पुरस्कृत्य नैव सः निषेधः अस्ति खलु सत्यं सत्यं। सुब्धातु
ष्ठ्यौ श्वष्कतीनां प्रतिषेधो वक्तव्यः इति वार्तिकं पूर्वं पठितं खलु। अतः षोपदेशः अस्ति चेदपि प्रकृते धात्वादेशः सः इत्यनेन सत्त्वं न भवति इति भावः। सत्सु निमित्तेषु अपि वार्तिकनिषेधकारणात् सत्त्वं न भवति इति भावः इति एतावान् विषयः अस्माभिः गते पाठे पठितः। तत्र लिटिरूपभेदः द्रष्टव्यः वर्तते। अयं पञ्चाधिकशततमः पाठः अस्माकं क्रमे भवादिप्रकरणस्य अस्य गतपाठः प्रवृत्तः। अधुना तावत् षडधिकशततमः पाठः भवादिप्रकरणस्य अस्य अस्माकं क्रमे आरब्धो भवति। तत्र कथयति व्याख्याता लिटितु षट्पूर्वाः खयः इति षकारवकारयोः निवृत्त्या ष्टुत्वनिवृत्तौ रूपमाः तिष्ठेव इति। एवं खलु। नाम तत्र यदा मूलोक्तं खलु अस्य द्वितीयो वर्णः थकारः ठकारो वा इति। थकारः यदा उच्यते तदा तत्र ष्टुत्वेन ठकारः लब्धः भवति इति खलु उच्यते। तदेव कथयति व्याख्या षट्पूर्वाः खय इति षकारवकारयोः निवृत्त्या। नाम यस्मिन् पक्षे अत्र द्वितीयः वर्णः थकारः भवति तस्मिन् पक्षे इदम् उच्यमानं वर्तते। एवं खलु। तर्हि कः अवशिष्यते? थ इत्येव अवशिष्यते। तर्हि षकारवकारयोः निवृत्तिः यदि जायते तर्हि ष्टुत्वमपि न भवति। थकारस्य स्थाने यः ठकारः भवति सः ठकारोपि न तिष्ठति। ष्टुत्वनिवृत्तौ रूपमाः तिष्ठेव इति। तर्हि तत्र का स्थितिः भवति? ष्ठिव ष्ठिव ष्ठि ष्ठिव नैव ष्ठिव ष्ठिव थि ठिव अभ्यासे चर्चा ति ष्ठिव पुगन्तलघुपथस्य च तिष्ठेव तिष्ठेव इति रूपं भवति। तर्हि अन्यानि रूपाणि कथं? मूले त्रीणि रूपाणि दत्तानि सन्ति। तिष्ठेव तिष्ठिवतुः तिष्ठिवुः। द्विवचने बहुवचने च तत्र असंयोगाल्लिठित् इत्यनेन कित्वात् गुणः न भवति। अतः तिष्ठेव तिष्ठिवतुः तिष्ठिवुः तिष्ठेविध तिष्ठिवथुः तिष्ठिव तिष्ठेव तिष्ठिव तिष्ठिम एवं रूपाणि भवन्ति। तिष्ठेव इति उक्तवान् खलु? आम्, तिष्ठेव इति। ततः अग्रे गच्छति। ठकारस्य स्वाभाविकत्वे तु नाम यदा ठकारः अत्र वर्तते इति यदा अङ्गीक्रियते नाम द्वितीयः वर्णः थकारः न ठकारः भवति। तिष्ठेव इति रूपं। तर्हि तदेव ष्ठिव ष्ठिव ततः ठि ठिव एवं खलु। ष्ठिव षट्पूर्वाः खयः। षट्पूर्वं वर्तते षकारः। खै प्रत्याहारे ठकारः अन्तर्भवति वा? खप छ ठ थ च एवम् एवम्। अतः ठि इति अवशिष्यते। अतः ठि ष्ठिव अभ्यासे चर्चा टि ष्ठिव तिष्ठेव लघुपदगुणश्च तिष्ठेव तिष्ठेव तिष्ठिवतुः तिष्ठिवुः एवं खलु। तिष्ठेविध तिष्ठिवथुः तिष्ठिव तिष्ठेव तिष्ठिव तिष्ठिम एवं रूपाणि भवन्ति। थकारद्वितीयत्वं यदा स्वीक्रियते तदा तिष्ठेव तिष्ठिवतुः तिष्ठिवुः इत्यादीनि रूपाणि तु उक्तान्येव इति भेदः अस्ति तत्र लिटि। सम्यक्। ततः अग्रे लकारो भवति लुट्। तत्र लुटि षित्प्रगत्वं भवति खलु शपः सत्वात्। अतः
ष्ठिवुकुलमुचमां शिति इति स्मर्तव्यम्। अतः ष्ठीविता ष्ठीवितारु ष्ठीवितारः ष्ठीवितासि ष्ठीवितास्तः ष्ठीवितास्थः ष्ठीवितास्मि ष्ठीवितास्वः ष्ठीवितास्मः इति लुटिरूपाणि। लृटि तत्र गुणः भविष्यति, परन्तु लुटि अपि गुणः लुटि दीर्घः भविष्यति इति विशेषः। लुटि नैव लुटि दीर्घः न भविष्यति खलु, तत्र अहमेव भ्रान्तः, यतोहि तत्र शप् नागच्छति खलु, अतः गुणः भविष्यति तावदेव। अतः लुटि ष्ठेविता ष्ठेवितारु ष्ठेवितारः ष्ठेवितासि ष्ठेवितास्थः ष्ठेवितास्थः ष्ठेवितास्मि ष्ठेवितास्वः ष्ठेवितास्मः एवं रूपाणि भवन्ति, न तु ष्ठीविता इति। अस्तु, लृटि अपि षित्परकत्वं न लभ्यते शपः अभावात्, यतोहि आर्धधातुकलकारः सः सार्वधातुकलकारेषु एव शप् भवति इति वयं जानीमः, कर्तृर्थे सार्वधातुके परे एव। अतः तत्रापि गुणः ष्ठेविष्यति ष्ठेविष्यतः ष्ठेविष्यन्ति ष्ठेविष्यसि ष्ठेविष्यथः ष्ठेविष्यथः ष्ठेविष्यामि ष्ठेविष्यावः ष्ठेविष्यामः एवं रूपाणि। तदनन्तरं लङ्लकारः भवति, तत्र दीर्घः भविष्यति वा न वा, यतोहि सार्वधातुकलकारः शप् परतः षित् लभ्यते, अतः ष्ठिवुकुलमुचमां षित् इत्यनेन दीर्घः। अष्ठीवत् अष्ठीवताम् अष्ठीवन् अष्ठीवः अष्ठीवतम् अष्ठीवता अष्ठीवम् अष्ठीवाव अष्ठीवाम। लिङ्लकारः अपि तादृशः एव, अतः ष्ठीवेत् तदेव, नाम ष्ठिवुकुलमुचमां षित् इत्यनेन दीर्घः। ष्ठीवेत् ष्ठीवेतां ष्ठीवेयुः ष्ठीवेः ष्ठीवेतं ष्ठीवेत ष्ठीवेयं ष्ठीवेव ष्ठीवेम एवं रूपाणि भवन्ति। सम्यक्। ततः अनन्तरं लिङ्लकारः आशिलिङ्लकारः भवति, तत्र मूले कथयति पश्यन्तु। हलिच इति दीर्घः ष्ठीव्यात्। हलिच इत्यनेन सूत्रेण आशिलिङ्लकारे दीर्घः भवति इकारस्य, अतः नाम ष्ठिवुकुलमुचमां षिति इत्यस्य निमित्तं नास्ति चेदपि हलिच इति प्रवर्तते। अतः ष्ठीव्यात् ष्ठीव्यास्तां ष्ठीव्यासुः ष्ठीव्याः ष्ठीव्यास्तं ष्ठीव्यास्त ष्ठीव्यासं ष्ठीव्यास्व ष्ठीव्यास्म एवं रूपाणि भवन्ति। तदनन्तरं लुङ्लकारः भवति, तत्र दीर्घो न भवति, पुगन्तलघुपदगुणः एव भवति, यतोहि षित्परकत्वं न लभ्यते। अतः अष्ठेवीत् अष्ठेविष्टाम् अष्ठेविषुः अष्ठेवीः अष्ठेविष्टम् अष्ठेविष्टा अष्ठेविषम् अष्ठेविश्व अष्ठेविष्म एवं रूपाणि भवन्ति। ततः लृङ् अष्ठेविष्यत् अष्ठेविष्यताम् अष्ठेविष्यन् अष्ठेविष्यः अष्ठेविष्यतम् अष्ठेविष्यत अष्ठेविष्यम् अष्ठेविष्याव अष्ठेविष्याम एवं लृङि रूपाणि भवन्ति। अत्रापि गुणः एव, दीर्घस्तु न षित्परकत्वाभावात्। षित्परकत्वं च लकारस्यास्य आर्धधातुकत्वात् न लभ्यते। स्य इति आर्धधातुकसंज्ञकः शपः अपवादभूतः भवति, अतः। सम्यक्। इति एतद्धातुगतः विशेषः भवति। अयं षष्ट्युत्तरपञ्चशततमः धातुः आसीत्। अधुना एकषष्ट्युत्तरपञ्चशततमः धातुः अग्रे आरभ्यते। व्याख्याता इङ्गितं करोति जिजये इति मूले उक्तं खलु, जिजये। किञ्च इदमपि कथयति मूले, अयमजन्तेषु पठितुं युक्तः। अत्र हलन्ताः खलु उच्यमानाः वर्तन्ते, तर्हि मध्ये आनीय किमर्थं पठनीयः, अजन्तेषु एव पठितुं शक्यते खलु इति ग्रन्थकारस्य कश्चन परामर्शः। सम्यक्। अग्रे कथयति जयः उत्कर्षप्राप्तिः इति। उत्कर्षस्य प्राप्तिः जयः इत्युच्यते। श्रेष्ठतायाः प्राप्तिः वा इति। व्याख्याता कथयति अकर्मकोऽयं जयति इति। तर्हि तत्र व्याख्याता कथयति जिधातुरनिट्कः
तदेव नाम पूर्वं सङ्कलनं कृतं खलु ऊदृदन्तैः इत्यादिषु। अतः अनिट्कः वर्तते, नाम सेट् नास्ति अयं धातुः। तर्हि तत्र लिटि लटि रूपाणि उच्यन्ते। जयति जयतः जयन्ति, जयसि जयतः जयथ, जयामि जयावः जयामः, एवं रूपाणि भवन्ति। सर्वत्रापि शपि परतः धातोः गुणः भवति, सार्वधातुकार्धधातुकयोः तस्य अयादेशः भवति इति विशेषः। एवं खलु। अपि च लिटि अत्र कश्चन विशेषः उच्यमानः वर्तते। स च विशेषः पठनीयः। तदर्थम् अग्रिमं सूत्रम् अत्र अस्माभिः पठनीयं भवति। सूत्रं वर्तते सन्लिटोर्चेः इत्यस्ति। तत्र सूत्रे सन्लिटोः इति एकं पदं वर्तते, जेः इति च अन्यत् पदं वर्तते। सञ्च लिट् च सन्लिटौ, तयोः सन्लिटोः, एवम् इतरेतरयोगद्वन्द्वः अत्र द्रष्टव्यः। जेः इति षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। आहत्य द्वे पदे अस्मिन् सूत्रे भवतः। तत्र व्याख्याता कथयति अभ्यासाच्च इति सूत्रात् अभ्यासात् इत्यनुवर्तते। चजोः कुभिण्यतोः इत्यस्मात् कु इति च। सन्लिटोरिति निमित्तसप्तमी अभ्यासे अन्वेति, नाम निमित्तसप्तमी तत्र वर्तते सन्लिटोः। कथयति तदा सन्लिणनिमित्तो यो अभ्यासः इत्यादि सूत्रार्थः द्रष्टव्यः मूले। जयतेः सन्लिणनिमित्तः यः अभ्यासः, नाम सनं निमित्तीकृत्य यः अभ्यासः भवति जी धातोः, नाम सनं निमित्तीकृत्य द्वित्वानन्तरं यः अभ्यासः लब्धः भवति इति भावः संज्ञोः इत्यनेन। लिणनिमित्तः नाम लिटन् निमित्तीकृत्य लिटि धातोरनभ्यासस्य इत्यनेन लब्धः यः भवति जी धातोः अभ्यासः ततः परस्य कुत्वं स्यात्। नाम अभ्यासात् परतः यः वर्णः वर्तते तस्य कुत्वं भवति, सः जकारः एव कथञ्चित् लभ्यते। एवं खलु। व्याख्याता कथयति सनि लिटि च अभ्यासात् परस्य कुत्वम् इति व्याख्याने तु सनि लिटि च अभ्यासात् परस्य, यदि एवं रीत्या व्याख्यानं कुर्यामः तर्हि तु यङ्लुमन्तात् सनि जेज ईषति इत्यत्र कुत्वं स्यात्, नाम अत्रापि अनपेक्षितस्थले अपि कुत्वं स्यात्। अतः सन्लिणनिमित्तो यः अभ्यासः इति व्याख्येयम् इति माधवः इति माधवाचार्यः कथयति इति भावः। तदिदञ्च सर्वं रहस्यं यङ्लुमन्तप्रकरणे इतोपि स्फुटीभविष्यति। भवतु। जिगाय व्याख्याता कथयति णलिद्वित्वे अर्थात् जिजि अ वृद्धौ जिजै अ उत्तरखण्डे जस्य कुत्वेन गः, नाम एतेन सन्लिटोर्जेः इत्यनेन कुत्वेन गः भवति। जिगै अ आयादेशः भवति, जिगाय इति भवति। द्विवचने जिज्ञतुः इति अस्ति खलु। कथयति कित्वात् गुणाभावः, कित्वात् गुणाभावो लिटि एकाच उपदेशेन दात्तात् इति इणनिषेधं बाधित्वा क्रादिनियमात् इति प्राप्ते थलि अचस्तास्तत्थल्यनडो नित्यम् इति तन्निषेधस्य भारद्वाजनियमात् विकल्पः। तदाह जिगयिथ जिगेथ इति मध्यमपुरुषस्य एकवचनविशेषः उच्यमानः वर्तते। ततः पूर्वं द्विवचने जिज्ञतुः इति भवति। अत्र वृद्धिः नास्ति, अत्र यण भवति तावदेव। जिज्ञतुः जिज्ञुः, तर्हि प्रथमपुरुषः कः? जिगाय जिज्ञतुः जिज्ञुः। मध्यमपुरुषे रूपद्वयं जिगयिथ जिगेथ, तदेव भारद्वाजनियमात् विकल्पः। ऋतो भारद्वाजे इत्यनेन
तच्च प्रकरणं पूर्वम् अस्माभिः विस्तरेण पठितम्। अतः मध्यमपुरुषस्य एकवचने विकल्पेन इडागमः भवति। अतः जिगैथ जिगेथ इति भवति। व्याख्याता कथयति जिग्यथुः जिग्या नाम मध्यमपुरुषस्य द्विवचने जिग्यथुः, बहुवचने जिग्या इति रूपं भवति। कथयति नणनुत्तमो वा इति मत्वा आह जिगाय जिगय। अणनुत्तमो वा इति पूर्वं पठितं खलु, अतः रूपद्वयं जिगाय जिगय। जिग्गीव जिग्गिम कथयति क्रादिनियमात् इटं मत्वा आह जिग्गीव जिग्गिम इति। कृसृभृ इत्यादि सूत्रं पठितं खलु, तेन यः नियमः कृतः, अतः इट् भवति। जिग्गीव जिग्गिम इति रूपाणि भवन्ति। तर्हि इमानि विशिष्टानि रूपाणि अत्र लिटि अस्य धातोः वर्तन्ते इति अवधानं कर्तव्यम्। अग्रे अस्ति जेता, मूले उक्तं खलु अनिट् अस्ति खलु अयं धातुः, अतः जेता इत्येव। जेता जेतारौ जेतारः, जेतासि जेतास्थः जेतास्थ जेतास्मि जेतास्वः जेतास्मः। एवं तत्र लुटि रूपाणि। व्याख्याता लृटः अपि रूपं कथयति जेष्यति। जेष्यति जेष्यतः जेष्यन्ति जेष्यसि जेष्यथः जेष्यतः जेष्यामि जेष्यावः जेष्यामः। सम्यक्। लोटि कथयति जयतु। जयतु जयतात् जयतां जयन्तु जय जयतात् जयतं जयत जयानि जयाव जयाम। सम्यक्। लङि लङः रूपं व्याख्यात्रा एकं प्रदत्तम् अजयत्। अतः अजयत् अजयताम् अजयन् अजयः अजयतम् अजयत अजयम् अजयाव अजयाम। विधिलिङ्गः रूपं न प्रदत्तं, तदस्माभिः वक्तव्यं। जयेत् जयेतां जयेयुः जयेः जयेतं जयेत जयेयं जयेव जयेम। व्याख्याता कथयति आशीर्लिङ्गे अकृसार्धातुकयोः इति दीर्घं मत्वा आह जीयात्। मूले अस्ति जीयात्। जियात् जिया जियास्तां जियासुः जियाः जियास्तं जियास्त जियासं जियास्व जियास्म। लुङः एकं रूपं मूले प्रदत्तं, व्याख्याता अपि तत्र इङ्गितं करोति अजैषीत् इति। कथयति सिचिवृद्धिः परस्मैपदेषु इति वृद्धिरिति भावः। सम्यक्। अतः अजैषीत् अजैष्टाम् अजैषुः अजैः अजैष्टम् अजैष्ट अजैषम् अजैष्व अजैष्मा। सम्यक्। ततः लृङः रूपमपि व्याख्यात्रा प्रदत्तम् अजेष्यत्। अजेष्यत् अजेष्यताम् अजेष्यन् अजेष्यः अजेष्यतम् अजेष्यत अजेष्यम् अजेष्याव अजेष्याम। एवं रूपाणि भवन्ति। अग्रे शर्वधातुः शोपदेशः शर्वधातुः शोपदेशः इति कथयति। सम्यक्। तत्र शर्व इत्यत्र आम् मूले उक्तः खलु अग्रिमः धातुः। आम्। परन्तु ततः पूर्वम् अन्येपि धातवः वर्तन्ते, ते द्रष्टव्याः। जी जये इति धातोः अनन्तरं जीवप्राणधारणे इति धातुः वर्तते, अकर्मको भवति। तस्य लिटः एकं रूपं मूले प्रदत्तं वर्तते, अन्यानि रूपाणि तु अस्माभिः द्रष्टव्यानि वर्तन्ते। तत्र लठि जीवति जीवतः जीवन्ति जीवसि जीवथः जीवथः जीवामि जीवावः जीवामः। लिटि जिजीव इति दत्तं खलु, जिजीव जिजीवतुः जिजीवुः जिजीविथ जिजीवथुः जिजीव जिजीव जिजीविव जिजीविम। सम्यक्। तदनन्तरं लुट् जीविता जीवितारौ जीवितारः जीवितासि जीवितास्थः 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 जीवितास्मि जीवितास्मः जीवितास्वः जीवितास्मः। ततः लृट् जीविष्यति जीविष्यतः जीविष्यन्ति जीविष्यसि जीविष्यथः जीविष्यथः जीविष्यामि जीविष्यावः जीविष्यामः। ततः लोट् जीवतु जीवतात् जीवतां जीवन्तु जीव जीवतात् जीवतं जीवत जीवानि जीवाव जीवाम। ततः लङ् अजीवत् अजीवताम् अजीवन् अजीवः अजीवतम् अजीवत अजीवम् अजीवाव अजीवाम। ततः लिङ्
जीवेत् जीवेतां जीवेयुः जीवेः जीवेतं जीवेत जीवेयं जीवेव जीवेम आशीर्लिङ्ग् जीव्यात् जीव्यास्तां जीव्यासुः जीव्याः जीव्यास्तं जीव्यास्त जीव्यासं जीव्यास्व जीव्यास्म तदनन्तरं लुङ् अजीवीत् अजीविष्टाम् अजीविषुः अजीवीः अजीविष्टम् अजीविष्ट अजीविषम् अजीविष्व अजीविष्म ततः लृङ् अजीविष्यत् अजीविष्यताम् अजीविष्यन् अजीविष्यः अजीविष्यतम् अजीविष्यत अजीविष्यम् अजीविष्याव अजीविष्याम सम्यक् इति एवं रूपाणि अत्र भवन्ति। अग्रे अस्ति पीव पीवमीव तीवणीव स्थौल्ये तस्य रूपद्वयम् एकमेकं रूपं प्रायः पिपीव मिमीव तितीव निमीव इति एकमेकं लिटः रूपं प्रदत्तं वर्तते। क्रमशः वदामः खलु स्थौल्यार्थे भवति स्थूलाः जायन्ते खलु जनाः तादृशे अर्थे भवति एवं खलु अतः पीव इत्यस्य रूपाणि वदामः पीवति पीवतः पीवन्ति पीवसि पीवतः पीवतः पीवामि पीवावः पीवामः लिट् पिपीव पिपीवतुः पिपीवुः पिपीविथ पिपीवथुः पिपीव पिपीव पिपीविव पिपीविम लुट् लिट् जातः लुट् पीविता पीवितारो पीवितारः पीवितासि पीवितास्थः पीवितास्थ पीवितास्मि पीवितास्मः पीवितास्मः लृट् पीविष्यति पीविष्यतः पीविष्यन्ति पीविष्यसि पीविष्यथः पीविष्यथः पीविष्यामि पीविष्यावः पीविष्यामः लोट् पीवतु पीवतात् पीवतां पीवन्तु पीव पीवतात् पीवतं पीवत पीवानि पीवाव पीवामः लङ् अपीवत् अपीवताम् अपीवन् अपीवः अपीवतम् अपीवत अपीवम् अपीवाव अपीवाम विधिलिङ् पीवेत् पीवेतां पीवेयुः पीवेः पीवेतं पीवेत पीवेयं पीवेव पीवेम आशीर्लिङ् पीव्यात् पीव्यास्तां पीव्यासुः पीव्याः पीव्यास्तं पीव्यास्त पीव्यासं पीव्यास्व पीव्यास्म लुङ् अपीवीत् अपीविष्टाम् अपीविषुः अपीवीः अपीविष्टम् अपीविष्ट अपीविषम् अपीविष्व अपीविष्म लृङ् अपीविष्यत् अपीविष्यताम् अपीविष्यन् अपीविष्यः अपीविष्यतम् अपीविष्यत अपीविष्यम् अपीविष्याव अपीविष्याम तदनन्तरम् अग्रे धातुः भवति मीव इति अस्यापि रूपाणि वदामः लट् मीवति मीवतः मीवन्ति मीवसि मीवथः मीवथः मीवामि मीवावः मीवामः लिट् मिमीव मिमीवतुः मिमीवुः मिमीविथ मिमीवथुः मिमीव मिमीव मिमीविव मिमीविम लुट् मीविता मीवितारो मीवितारः मीवितासि मीवितास्थः मीवितास्थ मीवितास्मि मीवितास्वः मीवितास्मः लृट् मीविष्यति मीविष्यतः मीविष्यन्ति मीविष्यसि मीविष्यथः मीविष्यथः मीविष्यामि मीविष्यावः मीविष्यामः लोट् मीवतु मीवतात् मीवतां मीवन्तु मीव मीवतात् मीवतं मीवत मीवानि मीवाव मीवाम लङ् अमीवत् अमीवताम् अमीवन् अमीवः अमीवतम् अमीवत अमीवम् अमीवाव अमीवाम लिङ् मीवेत् मीवेतां मीवेयुः मीवेः मीवेतं मीवेत मीवेयं मीवेव मीवेम आशीर्लिङ् मीव्यात् मीव्यास्तां मीव्यासुः मीव्याः मीव्यास्तं मीव्यास्त मीव्यासं मीव्यास्व मीव्यास्म लङ् लुङ् अमीवीत् अमीविष्टाम् अमीविषुः अमीवीः अमीविष्टम् अमीविष्ट अमीविषम् अमीविष्व अमीविष्म लृङ् अमीविष्यत् अमीविष्यताम् अमीविष्यन् अमीविष्यः अमीविष्यतम् अमीविष्यत अमीविष्यम् अमीविष्याव अमीविष्याम तदनन्तरम् अग्रे भवति तीव सर्वेपि स्थौल्यार्थाः तीवति तीवतः तीवन्ति तीवसि तीवथः तीवथ तीवामि तीवावः तीवामः लिट् तितीव तितीवतुः तितीवुः तितीविथ तितीवथुः तितीव तितीव तितीविव तितीविम लुट् तीविता तीवितारो तीवितारः तीवितासि तीवितास्थः तीवितास्थ तीवितास्मि तीवितास्वः तीवितास्मः लृट् तीविष्यति तीविष्यतः तीविष्यन्ति तीविष्यसि तीविष्यथः तीविष्यथः तीविष्यामि तीविष्यावः तीविष्यामः लोट् तीवतु तीवतात् तीवतां तीवन्तु तीवतीवतात् तीवतं तीवत तीवानि तीवाव तीवाम लङ् अतीवत् अतीवताम् अतीवन् अतीवः अतीवतम् अतीवत अतीवम् अतीवाव अतीवाम लिक् तीवेत् तीवेतां तीवेयुः तीवेः तीवेतं तीवेत तीवेयं तीवेव तीवेम लुङ्
नैव आशीर्लिङ्ग् तीव्या तीव्यास्तां तीव्यासुः तीव्याः तीव्यास्तं तीव्यास्ता तीव्यासं तीव्यास्व तीव्यास्म लङ् अतीवीत् अतीविष्टाम् अतीविषुः अतीवीः अतीविष्टम् अतीविष्ट अतीविषम् अतीविश्व अतीविष्म आशीर्लिङ्ग् अतीविष्यत् अतीविष्यताम् अतीविष्यन् अतीविष्यः अतीविष्यतम् अतीविष्यत अतीविष्यम् अतीविष्याव अतीविष्याम तदनन्तरम् अग्रे भवति णीव इति अणोपदेशः एषः भवति ततः अस्य अपि मौले एकमेव रूपं लिटः दत्तं वर्तते निनीव रूपाणि वदामः णोनः इत्यनेन नकारः भवति णकारस्य स्थाने अतः नीवति नीवतः नीवन्ति नीवसि नीवथः नीवथ नीवामि नीवावः नीवामः तदनन्तरम् अग्रे भवति लिट् निनीव निनीवतुः निनीवुः निनीविथ निनीवथुः निनीव निनीव निनीविव निनीविम लुट् नीविता नीवितारो नीवितारः नीवितासि नीवितास्तः नीवितास्थ नीवितास्मि नीवितास्वः नीवितास्मः लृट् नीविष्यति नीविष्यतः नीविष्यन्ति नीविष्यसि नीविष्यथः नीविष्यथः नीविष्यामि नीविष्यावः नीविष्यामः लोट् नीवतु नीवतात् नीवतां नीवन्तु नीव नीवतात् नीवतं नीवत नीवानि नीवाव नीवाम लङ् अनीवत् अनीवताम् अनीवन् अनीवः अनीवतम् अनीवत अनीवम् अनीवाव अनीवाम लिङ् नीवेत् नीवेतां नीवेयुः नीवेः नीवेतं नीवेत नीवेयं नीवेम नीवेयं नीवेव नीवेम आशीर्लिङ् नीव्यात् नीव्यास्तां नीव्यासुः नीव्याः नीव्यास्तं नीव्यास्त नीव्यासं नीव्यास्व नीव्यास्म लङ् अनीवीत् अनीविष्टाम् अनीविषुः अनीवीः अनीविष्टम् अनीविष्ट अनीविषम् अनीविश्व अनीविष्म लृङ् अनीविष्यत् अनीविष्यताम् अनीविष्यन् अनीविष्यः अनीविष्यतम् अनीविष्यत अनीविष्यम् अनीविष्याव अनीविष्याम सम्यक् अग्रे कथयति मूले क्षीवु क्षेवु निरसने धातुद्वयमपि उदित् वर्तते निरसनार्थे भवति तत्र प्रथमः तु ईदुपदः वर्तते द्वितीयः एदुपदः वर्तते एवं खलु तर्हि निरसनं नाम एकप्रकारेण क्षेपणं वा अथवा अपाकरणं वा क्षीवु इत्यस्य रूपाणि आदौ वदामः क्षीव इति अवशिष्यते उकारस्य इति भवति अतः क्षीवति क्षीवतः क्षीवन्ति क्षीवसि क्षीवथः क्षीवथः क्षीवामि क्षीवावः क्षीवामः ततः लिट् चिक्षीव चिक्षीवतुः चिक्षीवुः चिक्षीविथ चिक्षीवथुः चिक्षीव चिक्षीव चिक्षीविव चिक्षीविम ततः लुट् क्षीविता क्षीवितारो क्षीवितारः क्षीवितासि क्षीवितास्थः क्षीवितास्थः क्षीवितास्मि क्षीवितास्वः क्षीवितास्मः ततः लृट् क्षीविष्यति क्षीविष्यतः क्षीविष्यन्ति क्षीविष्यसि क्षीविष्यथः क्षीविष्यथः क्षीविष्यामि क्षीविष्यावः क्षीविष्यामः लोट् क्षीवतु क्षीवतात् क्षीवतां क्षीवन्तु क्षीव क्षीवतात् क्षीवतं क्षीवत क्षीवाणि क्षीवाव क्षीवाम अणत्वं भवेत् खलु लङ् अक्षीवत् अक्षीवताम् अक्षीवन् अक्षीवः अक्षीवतम् अक्षीवत अक्षीवम् अक्षीवाव अक्षीवाम लिङ् क्षीवेत् क्षीवेतां क्षीवेयुः क्षीवेः क्षीवेतं क्षीवेत क्षीवेयं क्षीवेव क्षीवेम आशीर्लिङ् क्षीव्यात् क्षीव्यास्तां क्षीव्यासुः क्षीव्याः क्षीव्यास्तं क्षीव्यास्त क्षीव्यासं क्षीव्यास्व क्षीव्यास्म लङ् अक्षीवित् नैव लुङ् अक्षीवीत् अक्षीविष्टाम् अक्षीविषुः अक्षीवीः अक्षीविष्टम् अक्षीविष्ट अक्षीविषम् अक्षीविश्व अक्षीविष्म लृङ् अक्षीविष्यत् अक्षीविष्यताम् अक्षीविष्यन् अक्षीविष्यः अक्षीविष्यतम् अक्षीविष्यत अक्षीविष्यम् अक्षीविष्याव अक्षीविष्याम अग्रे क्षेवु क्षेवु अस्यापि अस्य क्षेव इति अवशिष्यते उकारस्य इति संज्ञा इति भावः अतः क्षेवति क्षेवतः क्षेवन्ति क्षेवसि क्षेवथः क्षेवथः क्षेवामि क्षेवावः क्षेवामः अभ्यासादिकार्यं कृत्वा चिक्षेव लिटि चिक्षेव चिक्षेवतुः चिक्षेवुः चिक्षेविथ चिक्षेवथुः चिक्षेव चिक्षेव चिक्षेविव चिक्षेविम लुट्
क्षेविता क्षेवितारो क्षेवितारः क्षेवितासि क्षेवितास्थः क्षेवितास्थ क्षेवितास्मि क्षेवितास्वः क्षेवितास्मः। ततः लृट् क्षेविष्यति क्षेविष्यतः क्षेविष्यन्ति क्षेविष्यसि क्षेविष्यथः क्षेविष्यथः क्षेविष्यामि क्षेविष्यावः क्षेविष्यामः। ततः लोट् क्षेवतु क्षेवतात् क्षेवतां क्षेवन्तु क्षेव क्षेवतात् क्षेवतं क्षेवत क्षेवाणि क्षेवाव क्षेवाम। ततः लङ् अक्षेवत् अक्षेवताम् अक्षेवन् अक्षेवः अक्षेवतम् अक्षेवत अक्षेवम् अक्षेवाव अक्षेवाम। लिङ् क्षेवेत् क्षेवेया क्षेवेत् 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 क्षेवेतां क्षेवेयुः क्षेवेः क्षेवेतं क्षेवेत क्षेवेयं क्षेवेव क्षेवेम। ततः आशीर्लिङ् क्षेव्यात् क्षेव्यास्तं क्षेव्यासुः क्षेव्याः क्षेव्यास्तं क्षेव्यास्त क्षेव्यासं क्षेव्यास्व क्षेव्यास्म। लुङ् अक्षेवीत् अक्षेविष्टाम् अक्षेविषुः अक्षेवीः अक्षेविष्टम् अक्षेविष्ट अक्षेविषम् अक्षेविष्व अक्षेविष्म। ततः लृङ् अक्षेविष्यत् अक्षेविष्यताम् अक्षेविष्यन् अक्षेविष्यः अक्षेविष्यतम् अक्षेविष्यत अक्षेविष्यम् अक्षेविष्याव अक्षेविष्याम। अग्रे मूले कथयति उर्वी द्रुवी ध्रुवी द्रुवी ध्रुवी हिंसार्थाः एते धातवः हिंसार्थाः भवन्ति इति। तत्र आदौ प्रथमः एषु वर्तते यः उर्वी इति तस्य रूपाणि वदामः। ईदितः वर्तन्ते एते सर्वेपि। अतः सर्वेषाम् उर्वदुर्वधुर्व उर्वतुर्व धुर्वदुर्वधुर्व एवं नाम वकारान्तत्वमेव अवशिष्यते अस्माकं सविधे अनुबन्धलोपं कृत्वा इति भावः। तर्हि उर्व इत्यस्य रूपाणि वदामः। तत्र कथयति उपधायाञ्च इति दीर्घः एवं खलु। तत्र सर्वत्र उपधायाञ्च इति यत् सूत्रं पठितं तेन सूत्रेण अत्र दीर्घः अवगन्तव्यः। अतः धातौ उर्व इति वर्तते, परन्तु उपधायाञ्च इत्यनेन दीर्घे सति तच्च सूत्रं पूर्वं पठितम् अस्ति। अतः ऊर्वति ऊर्वतः ऊर्वन्ति ऊर्वसि ऊर्वथः ऊर्वथ ऊर्वाणि क्षन्तव्यः ऊर्वामि ऊर्वावः ऊर्वामः। व्याख्यायां मूले तत्र लिटः एकं रूपं दत्तम् ऊर्वाञ्चकार। यतोहि इजादिः गुरुवांश्च सम्पद्यते, अतः ऊर्वाञ्चकार ऊर्वाञ्चक्रतुः ऊर्वाञ्चक्रुः ऊर्वाञ्चकर्थ ऊर्वाञ्चक्रतुः ऊर्वाञ्चक्र ऊर्वाञ्चकार ऊर्वाञ्चकर ऊर्वाञ्चक्रिव ऊर्वाञ्चकृम। तदनन्तरं भू धातोः अनुप्रयोगे ऊर्वां बभूव ऊर्वां बभूवतुः ऊर्वां बभूवुः ऊर्वां बभूविथ ऊर्वां बभूवथुः ऊर्वां बभूव ऊर्वां बभूव ऊर्वां बभूविव ऊर्वां बभूविम। ततः अस् धातोः अनुप्रयोगः ऊर्वामास ऊर्वामासतुः ऊर्वामासुः ऊर्वामासिथ ऊर्वामासथुः ऊर्वामास ऊर्वामास ऊर्वामासिव ऊर्वामासिम। ततः लुट् ऊर्विता ऊर्वितारु ऊर्वितारः ऊर्वितासि ऊर्वितास्थः ऊर्वितास्थ ऊर्वितास्मि ऊर्वितास्वः ऊर्वितास्मः। ततः लृट् ऊर्विष्यति ऊर्विष्यतः ऊर्विष्यन्ति ऊर्विष्यसि ऊर्विष्यथः ऊर्विष्यथ ऊर्विष्यामि ऊर्विष्यावः ऊर्विष्यामः। ततः लोट् ऊर्वतु ऊर्वतात् ऊर्वताम् ऊर्वन्तु ऊर्व ऊर्वतात् ऊर्वतम् ऊर्वत ऊर्वाणि ऊर्वाव ऊर्वाम। लङि आडागमः आटश्चति वृद्धिः एतद्वयं स्मर्तव्यम्। और्वत् और्वताम् और्वन् और्वः और्वतम् और्वत और्वम् और्वाव और्वाम। तदनन्तरं विधिलिङ् ऊर्वेत् ऊर्वेताम् ऊर्वेयुः ऊर्वेः ऊर्वेतम् ऊर्वेत ऊर्वेयम् ऊर्वेव ऊर्वेम। ततः आशीर्लिङ् ऊर्व्यात् ऊर्व्यास्ताम् ऊर्व्यासुः ऊर्व्याः ऊर्व्यास्तम् ऊर्व्यास्त ऊर्व्यासम् ऊर्व्यास्व ऊर्व्यास्म। ततः लुङ् और्वीत् और्विष्टाम् और्विषुः और्वीः और्विष्टम् और्विष्ट और्विषम् और्विश्व और्विष्म। ततः लृङ् और्विष्यत् और्विष्यताम् और्विष्यन् और्विष्यः और्विष्यतम् और्विष्यत और्विष्यम् और्विष्याव और्विष्याम। इति ऊर्वी इत्यस्य रूपाणि। अग्रे वर्तते तुर्वी। तस्य मूले एकं रूपं दत्तं तुतूर्व।
अत्रापि उपधायाञ्च इति स्मर्तव्यम्। अतः तत्र लिटि आदौ लटि तूर्वति तूर्वतः तूर्वन्ति तूर्वसि तूर्वतः तूर्वथा तूर्वामि तूर्वावः तूर्वामः। लिट् तुतूर्व तुतूर्वतुः तुतूर्वुः तुतूर्विथ तुतूर्वथुः तुतूर्व तुतूर्व तुतूर्विव तुतूर्विम। लुट् तूर्विता तूर्वितारौ तूर्वितारः तूर्वितासि तूर्वितास्थः तूर्वितास्थः तूर्वितास्मि तूर्वितास्वः तूर्वितास्मः। लृट् तूर्विष्यति तूर्विष्यतः तूर्विष्यन्ति तूर्विष्यसि तूर्विष्यथः तूर्विष्यथः तूर्विष्यामि तूर्विष्यावः तूर्विष्यामः। लोट् तूर्वतु तूर्वतात् तूर्वतां तूर्वन्तु तूर्वतूर्वतात् तूर्वतं तूर्वत तूर्वाणि तूर्वाव तूर्वाम। लङ् अतूर्वत् अतूर्वताम् अतूर्वन् अतूर्वः अतूर्वतम् अतूर्वत अतूर्वम् अतूर्वाव अतूर्वाम। लिङ् तूर्वेत् तूर्वेतां तूर्वेयुः तूर्वेः तूर्वेतं तूर्वेत तूर्वेयं तूर्वेव तूर्वेम। आशीर्लिङ् तूर्व्यात् तूर्व्यास्तां तूर्व्यासुः तूर्व्याः तूर्व्यास्तं तूर्व्यास्त तूर्व्यासं तूर्व्यास्व तूर्व्यास्म। लङ् नैव लुङ् अतूर्वीत् अतूर्विष्टाम् अतूर्विषुः अतूर्वीः अतूर्विष्टम् अतूर्विष्टा अतूर्विषम् अतूर्विश्व अतूर्विष्म। लृङ् अतूर्विष्यत् अतूर्विष्यताम् अतूर्विष्यन् अतूर्विष्यः अतूर्विष्यतम् अतूर्विष्यत अतूर्विष्यम् अतूर्विष्याव अतूर्विष्याम। ततः अग्रे भवति थुर्वी तस्य थुर्व इति अवशिष्यते। थूर्वति थूर्वतः थूर्वन्ति थूर्वसि थूर्वथः थूर्वथः थूर्वामि थूर्वावः थूर्वामः। लिट् तुथूर्व तुथूर्वतुः तुथूर्वुः तुथूर्विथ तुथूर्वथुः तुथूर्व तुथूर्व तुथूर्विव तुथूर्विम। ततः लुट् थूर्विता थूर्वितारौ थूर्वितारः थूर्वितासि थूर्वितास्थः थूर्वितास्थ थूर्वितास्मि थूर्वितास्वः थूर्वितास्मः। ततः लृट् थूर्विष्यति थूर्विष्यतः थूर्विष्यन्ति थूर्विष्यसि थूर्विष्यथः थूर्विष्यथ थूर्विष्यामि थूर्विष्यावः थूर्विष्यामः। लोट् थूर्वतु थूर्वतात् थूर्वतां थूर्वन्तु थूर्वतात् थूर्वतं थूर्वत थूर्वाणि थूर्वाव थूर्वाम। लङ् अथूर्वत् अथूर्वताम् अथूर्वन् अथूर्वः अथूर्वतम् अथूर्वत अथूर्वम् अथूर्वाव अथूर्वाम। लिङ् थूर्वेत् थूर्वेतां थूर्वेयुः थूर्वेः थूर्वेतं थूर्वेत थूर्वेयं थूर्वेव थूर्वेम। आशिलिङ् थूर्व्यात् थूर्व्यास्तां थूर्व्यासुः थूर्व्याः थूर्व्यास्तं थूर्व्यास्त थूर्व्यासं थूर्व्यास्व थूर्व्यास्म। लुङ् अथूर्वीत् अथूर्विष्टाम् अथूर्विषुः अथूर्वीः अथूर्विष्टम् अथूर्विष्टा अथूर्विषम् अथूर्विश्व अथूर्विष्म। लृङ् अथूर्विष्यत् अथूर्विष्यताम् अथूर्विष्यन् अथूर्विष्यः अथूर्विष्यतम् अथूर्विष्यत अथूर्विष्यम् अथूर्विष्याव अथूर्विष्याम। अग्रे भवति दूर्वी। अस्य लट् भवति दूर्वति दूर्वतः दूर्वन्ति दूर्वसि दूर्वतः दूर्वथ दूर्वाणि दूर्वाव दूर्वाम। लिट् दुदूर्व दुदूर्वतुः दुदूर्वुः दुदूर्विथ दुदूर्वथुः दुदूर्व दुदूर्विव दुदूर्विम। लोट् दूर्विता दूर्वितारौ दूर्वितारः दूर्वितासि दूर्वितास्थः दूर्वितास्थ दूर्वितास्मि दूर्वितास्वः दूर्वितास्मः। लृट् दूर्विष्यति दूर्विष्यतः दूर्विष्यन्ति दूर्विष्यसि दूर्विष्यथः दूर्विष्यथः दूर्विष्यामि दूर्विष्यावः दूर्विष्यामः। लोट् दूर्वतु दूर्वतात् दूर्वतां दूर्वन्तु दूर्वतात् दूर्वतं दूर्वत दूर्वाणि दूर्वाव दूर्वाम। लङ् अदूर्वत् अदूर्वताम् अदूर्वन् अदूर्वः अदूर्वतम् अदूर्वत अदूर्वम् अदूर्वाव अदूर्वाम। लिङ् दूर्वेत् दूर्वेतां दूर्वेयुः दूर्वेः दूर्वेतं दूर्वेत दूर्वेयं दूर्वेव दूर्वेम। आशिलिङ् दूर्व्यात् दूर्व्यास्तां दूर्व्यासुः दूर्व्याः दूर्व्यास्तं दूर्व्यास्त दूर्व्यासं दूर्व्यास्व दूर्व्यास्म। लुङ् अदूर्वीत् अदूर्विष्टाम् अदूर्विषुः अदूर्वीः अदूर्विष्टम् अदूर्विष्ट अदूर्विषम् अदूर्विश्व अदूर्विष्म। आशिलिङ् आशिलिङ् इति न लृङ् लकारः अदूर्विष्यत् अदूर्विष्यताम् अदूर्विष्यन् अदूर्विष्यः अदूर्विष्यतम् अदूर्विष्यत अदूर्विष्यम् अदूर्विष्याव अदूर्विष्याम। अग्रे भवति धूर्वी इति।
तस्य लटि धूर्वति धूर्वतः धूर्वन्ति धूर्वसि धूर्वथः धूर्वथः धूर्वामि धूर्वावः धूर्वामः। लिट् दुधूर्व दुधूर्वतुः दुधूर्वुः दुधूर्व दुधूर्वितः दुधूर्वथुः दुधूर्व दुधूर्व दुधूर्विव दुधूर्विम। लोट् अग्रे भवति लुट् धूर्विता धूर्वितारो धूर्वितारः धूर्वितासि धूर्वितास्थः धूर्वितास्थः धूर्वितास्मि धूर्वितास्वः धूर्वितास्मः। लृट् धूर्विष्यति धूर्विष्यतः धूर्विष्यन्ति धूर्विष्यसि धूर्विष्यतः धूर्विष्यथः धूर्विष्यामि धूर्विष्यावः धूर्विष्यामः। लोट् धूर्वतु धूर्वता धूर्वतां धूर्वन्तु धूर्व धूर्वता धूर्वतं धूर्वत धूर्वाणि धूर्वाव धूर्वाम। ततः लङ् अधूर्वत् अधूर्वताम् अधूर्वन् अधूर्वः अधूर्वतम् अधूर्वत अधूर्वम् अधूर्वाव अधूर्वाम। लिङ् धूर्वेत् धूर्वेतां धूर्वेयुः धूर्वेः धूर्वेतं धूर्वेत धूर्वेयं धूर्वेव धूर्वेम। आशीर्लिङ् धूर्व्यात् धूर्व्यास्तां धूर्व्यासुः धूर्व्याः धूर्व्यास्तं धूर्व्यास्त धूर्व्यासं धूर्व्यास्व धूर्व्यास्म। लुङ् अधूर्वीत् अधूर्विष्टाम् अधूर्विषुः अधूर्वीः अधूर्विष्टम् अधूर्विष्ट अधूर्विषम् अधूर्विश्व अधूर्विश्व। लृङ् अधूर्विष्यत् अधूर्विष्यताम् अधूर्विष्यन् अधूर्विष्यः अधूर्विष्यतम् अधूर्विष्यत अधूर्विष्यम् अधूर्विष्याव अधूर्विष्याम। एवं रूपाणि भवन्ति एतेषां हिंसार्थकानां धातूनाम्। अग्रे गुर्वी उद्यमने इति कथ्यते। तस्य रूपद्वयं च कथ्यते। गूर्वति जुगूर्व उद्यमनार्थे इदं भवति, नाम उन्नतिविशेषः। आम् तर्हि गुर्वी इति खलु अत्रापि उपधायाञ्चित्यनेन दीर्घः सर्वत्र स्मर्तव्यः। अतः गूर्वति गूर्वतः गूर्वन्ति गूर्वसि गूर्वथः गूर्वथः गूर्वामि गूर्वावः गूर्वामः इति लट् लिटि जुगूर्व जुगूर्वतुः जुगूर्वुः जुगूर्विथः जुगूर्वथुः जुगूर्व जुगूर्व जुगूर्विव जुगूर्विम। लुट् गूर्विता गूर्वितारो गूर्वितारः गूर्वितासि गूर्वितास्थः गूर्वितास्थः गूर्वितास्मि गूर्वितास्वः गूर्वितास्मः। लृट् गूर्विष्यति गूर्विष्यतः गूर्विष्यन्ति गूर्विष्यसि गूर्विष्यथः गूर्विष्यथः गूर्विष्यामि गूर्विष्यावः गूर्विष्यामः। लोट् गूर्वतु गूर्वतात् गूर्वतां गूर्वन्तु गूर्व गूर्वतात् गूर्वतं गूर्वत गूर्वाणि गूर्वाव गूर्वाम। लङ् अगूर्वत् अगूर्वत् अगूर्वताम् अगूर्वन् अगूर्वः अगूर्वतम् अगूर्वत अगूर्वम् अगूर्वाव अगूर्वाम। तदनन्तरं लिङ् गूर्वेत् गूर्वेतां गूर्वेयुः गूर्वेः गूर्वेतं गूर्वेत गूर्वेयं गूर्वेव गूर्वेम। आशीर्लिङ् गूर्व्यात् गूर्व्यास्तां गूर्व्यासुः गूर्व्याः गूर्व्यास्तं गूर्व्यास्त गूर्व्यासं गूर्व्यास्व गूर्व्यास्म। तदनन्तरं तत्र भवति लुङ्लकारः अगूर्वीत् अगूर्विष्टाम् अगूर्विषुः अगूर्वीः अगूर्विष्टम् अगूर्विष्ट अगूर्विषम् अगूर्विश्व अगूर्विश्म। ततः लृङ् अगूर्विष्यत् अगूर्विष्यताम् अगूर्विष्यन् अगूर्विष्यः अगूर्विष्यतम् अगूर्विष्यत अगूर्विष्यम् अगूर्विष्याव अगूर्विष्याम। अग्रे भवति मूर्वी इति मूर्वीबन्धने इति अस्ति खलु 570-500तमः धातुः। अयं बन्धनार्थे वर्तते। अतः लटि अत्रापि तदेव उपधायाञ्चति स्मर्तव्यम्। मूर्वति मूर्वतः मूर्वन्ति मूर्वसि मूर्वथः मूर्वथः मूर्वाणि मूर्वाव मूर्वाम। ततः लिट् मुमूर्व मुमूर्वतुः मुमूर्वुः मुमूर्व मुमूर्वथुः मुमूर्व मुमूर्विव मुमूर्व मुमूर्विव मुमूर्विम। ततः लुट् मूर्विता मूर्वितारो मूर्वितारः मूर्वितासि मूर्वितास्थः मूर्वितास्थः मूर्वितास्मि मूर्वितास्वः मूर्वितास्मः। ततः लृट् मूर्विष्यति मूर्विष्यतः मूर्विष्यन्ति मूर्विष्यसि मूर्विष्यथः मूर्विष्यथः मूर्विष्यामि मूर्विष्यावः मूर्विष्यामः। ततः लोट्
मूर्वतु मूर्वतात् मूर्वतां मूर्वन्तु मूर्वतात् मूर्वतं मूर्वतां मूर्वाणि मूर्वाव मूर्वाम। ततः लङ् अमूर्वत् अमूर्वताम् अमूर्वन् अमूर्वः अमूर्वतम् अमूर्वत अमूर्वम् अमूर्वाव अमूर्वाम। ततः लिङ् मूर्वेत् मूर्वेतां मूर्वेयुः मूर्वेः मूर्वेतं मूर्वेत मूर्वेयं मूर्वेव मूर्वेम। ततः आशीर्लिङ् मूर्व्यात् मूर्व्यास्तां मूर्व्यासुः मूर्व्याः मूर्व्यास्तं मूर्व्यास्तं मूर्व्यासं मूर्व्यास्व मूर्व्यास्म। ततः लुङ् अमूर्वीत् अमूर्विष्टाम् अमूर्विषुः अमूर्वीः अमूर्विष्टम् अमूर्विष्ट अमूर्विषम् अमूर्विश्व अमूर्विष्म। ततः लृङ् अमूर्विष्यत् अमूर्विषताम् अमूर्विषन् अमूर्विष्यः अमूर्विष्यतम् अमूर्विष्यत अमूर्विष्यम् अमूर्विष्याव अमूर्विष्याम। अग्रे कथयति मूले पूर्वपर्वमर्वपूरणे इति त्रयः धातवः पूरणार्थकः। पूर्व इत्यत्रापि उपधायाञ्च इत्यनेन दीर्घः अवगन्तव्यः। अतः पूर्वति पूर्वतः पूर्वन्ति पूर्वसि पूर्वतः पूर्वतः पूर्वाणि नैव पूर्वामि पूर्वाव पूर्वाम। लिट् पुपूर्व पुपूर्वतुः पुपूर्वुः पुपूर्विथ पुपूर्वथुः पुपूर्व पुपूर्व पुपूर्विव पुपूर्विम। तदनन्तरं लोट् नैव लुट् पूर्विता पूर्वितारो पूर्वितारः पूर्वितासि पूर्वितास्थः पूर्वितास्थः पूर्वितास्मि पूर्वितास्वः पूर्वितास्मः। अग्रे भवति लृट् पूर्विष्यति पूर्विष्यतः पूर्विष्यन्ति पूर्विष्यसि पूर्विष्यतः पूर्विष्यतः पूर्विष्यामि पूर्विष्यावः पूर्विष्यामः। लोट् पूर्वतु पूर्वतात् पूर्वतां पूर्वन्तु पूर्वपूर्वतात् पूर्वतं पूर्वत पूर्वाणि पूर्वाव पूर्वाम। लङ् अपूर्वत् अपूर्वताम् अपूर्वन् अपूर्वः अपूर्वतम् अपूर्वत अपूर्वम् अपूर्वाव अपूर्वाम। लिङ् पूर्वेत् पूर्वेतां पूर्वेयुः पूर्वेः पूर्वेतं पूर्वेत पूर्वेयं पूर्वेव पूर्वेम। आशीर्लिङ् पूर्व्यात् पूर्व्यास्तां पूर्व्यासुः पूर्व्याः पूर्व्यास्तं पूर्व्यास्त पूर्व्यासं पूर्व्यास्व पूर्व्यास्म। ततः लुङ् अपूर्वीत् अपूर्विष्टाम् अपूर्विषुः अपूर्वीः अपूर्विष्टम् अपूर्विष्ट अपूर्विषम् अपूर्विष्याव अपूर्विष्याम। ततः लृङ् अपूर्विष्यत् अपूर्विष्यताम् अपूर्विष्यन् अपूर्विष्यः अपूर्विष्यतम् अपूर्विष्यत अपूर्विष्यम् अपूर्विष्याव अपूर्विष्याम। अनन्तरं वर्तते पर्व इदमपि पूरणे। पर्वति पर्वतः पर्वन्ति पर्वसि पर्वतः पर्वतः पर्वामि पर्वावः पर्वामः। सकर्मकः एते। तथा लिट् पपर्व पपर्वतुः पपर्वुः पपर्विथः पपर्वथुः पपर्व पपर्व पपर्विव पपर्विम। पपर्व एवं सम्यक् उपधावृद्धिः न भवति यतोहि उपधायाम् अवर्णः एव नास्ति उपधा अवर्णः एव नास्ति। अस्तु अग्रे लुट् पर्विता पर्वितारो पर्वितारः पर्वितासि पर्वितास्थः पर्वितास्थः पर्वितास्मि पर्वितास्वः पर्वितास्मः। ततः लृट् प्रविश्यति पर्विष्यतः पर्विष्यन्ति पर्विष्यसि पर्विष्यतः पर्विष्यतः पर्विष्यामि पर्विष्यावः पर्विष्यामः। ततः लोट् पर्वतु पर्वतात् पर्वतां पर्वन्तु पर्व पर्वतात् पर्वतं पर्वत पर्वाणि पर्वाव पर्वाम। ततः लङ् अपर्वत् अपर्वताम् अपर्वन् अपर्वः अपर्वतम् अपर्वत अपर्वम् अपर्वाव अपर्वाम। ततः लिङ् पर्वेत् पर्वेतां पर्वेयुः पर्वेः पर्वेतं पर्वेत पर्वेयं पर्वेव पर्वेम। आशीर्लिङ् पर्व्यात् पर्व्यास्तां पर्व्यासुः पर्व्याः पर्व्यास्तं पर्व्यास्त पर्व्यासं पर्व्यास्व पर्व्यास्म। ततः लुङ् अपर्वीत् अपर्विष्टाम् अपर्विषुः अपर्वीः अपर्विष्टम् अपर्विष्ट अपर्विषम् अपर्विश्व अपर्विष्म। ततः लृङ् अपर्विष्यत् अपर्विष्यताम् अपर्विष्यन् अपर्विष्यः अपर्विष्यतम् अपर्विष्यत अपर्विष्यम् अपर्विष्याव अपर्विष्याम। अग्रे भवति मर्व मर्वति मर्वतः मर्वन्ति मर्वसि मर्वतः मर्वतः मर्वाणि मर्वामि मर्वाव मर्वाम इति लट् लिटि ममर्व ममर्वतुः ममर्वुः ममर्विथ ममर्वथुः ममर्व ममर्व ममर्विव ममर्विम। ततः लुट् मर्विता मर्वितारो मर्वितारः मर्वितासि मर्वितास्थः मर्वितास्थः मर्वितास्मि मर्वितास्वः मर्वितास्मः। तदनन्तरं लृट् मर्विष्यति मर्विष्यतः मर्विष्यन्ति मर्विष्यसि मर्विष्यतः मर्विष्यतः मर्विष्यामि मर्विष्यावः मर्विष्यामः। तदनन्तरं लोट्
मर्वतु मर्वतात् मर्वतां मर्वन्तु मर्व मर्वतात् मर्वतं मर्वतं मर्वाणि मर्वाव मर्वामः। ततः लङ् अमर्वत् अमर्वताम् अमर्वन् अमर्वः अमर्वतम् अमर्वत अमर्वम् अमर्वाव अमर्वामः। ततः लिङ् मर्वेत् मर्वेतां मर्वेयुः मर्वेः मर्वेतं मर्वेतं मर्वेयं मर्वेव मर्वेम। आशिलिङ् मर्व्यात् मर्व्यास्तां मर्व्यासुः मर्व्याः मर्व्यास्तं मर्व्यास्तं मर्व्यासं मर्व्यास्व मर्व्यास्म। ततः लुङ् अमर्वीत् अमर्विष्टाम् अमर्विषुः अमर्वीः अमर्विष्टम् अमर्विष्ट अमर्विषम् अमर्विष्वा अमर्विष्व अमर्विष्म अमर्विषम् अमर्विष्व अमर्विष्म। ततः लृङ् अमर्विष्यत् अमर्विष्यताम् अमर्विष्यन् अमर्विष्यः अमर्विष्यतम् अमर्विष्यत अमर्विष्यम् अमर्विष्याव अमर्विष्यामः। अग्रे भवति चर्व। चर्व अदने अदनार्थे भवति। अदनं नाम भक्षणम्। अदभक्षणे इति अग्रे पठिष्यते सः धातुः। अस्तु तर्हि चर्वति चर्वतः चर्वन्ति चर्वसि चर्वतः चर्वतः चर्वामि चर्वावः चर्वामः। ततः लिट् चचर्व चचर्वतुः चचर्वुः चचर्विथ चचर्वतुः चचर्व चचर्व चचर्विव चचर्विम। ततः लुट् चर्विता चर्वितारो चर्वितारः चर्वितासि चर्वितास्थः चर्वितास्थ चर्वितास्मि चर्वितास्वः चर्वितास्मः। ततः लृट् चर्विष्यति चर्विष्यतः चर्विष्यन्ति चर्विष्यसि चर्विष्यतः चर्विष्यतः चर्विष्यामि चर्विष्यावः चर्विष्यामः। ततः लोट् चर्वतु चर्वतात् चर्वतां चर्वन्तु चर्वचर्वतात् चर्वतं चर्वत चर्वाणि चर्वाव चर्वामः। ततः लङ् अचर्वत् अचर्वताम् अचर्वन् अचर्वः अचर्वतम् अचर्वत अचर्वम् अचर्वाव अचर्वामः। लिङ् चर्वेत् चर्वेतां चर्वेयुः चर्वेः चर्वेतं चर्वेत चर्वेयं चर्वेव चर्वेम। आशिलिङ् चर्व्यात् चर्व्यास्तां चर्व्यासुः चर्व्याः चर्व्यास्तं चर्व्यास्त चर्व्यासं चर्व्यास्व चर्व्यास्म। ततः लुङ् अचर्वीत् अचर्विष्टाम् अचर्विषुः अचर्वीः अचर्विष्टम् अचर्विष्ट अचर्विषम् अचर्विष्व अचर्विष्म। लृङ् अचर्विष्यत् अचर्विष्यताम् अचर्विष्यन् अचर्विष्यः अचर्विष्यतम् अचर्विष्यत अचर्विष्यम् अचर्विष्याव अचर्विष्याम। अग्रे वर्तते भर्वहिंसायां। हिंसार्थकः अयं धातुः। अतः लटि भर्वति भर्वतः भर्वन्ति भर्वसि भर्वतः भर्वत भर्वामि भर्वावः भर्वामः। लिट् बभर्व बभर्वतुः बभर्वुः बभर्विथ बभर्वथुः बभर्व बभर्विव बभर्विम। ततः लुट् भर्विता भर्वितारो भर्वितारः भर्वितासि भर्वितास्थः भर्वितास्थ भर्वितास्मि भर्वितास्वः भर्वितास्मः। ततः लृट् भर्विष्यति भर्विष्यतः भर्विष्यन्ति भर्विष्यसि भर्विष्यतः भर्विष्यथ भर्विष्यामि भर्विष्यावः भर्विष्यामः। ततः लोट् भर्वतु भर्वतात् भर्वतां भर्वन्तु भर्व भर्वतात् भर्वतं भर्वत भर्वाणि भर्वाव भर्वाम। ततः लङ् अभर्वत् अभर्वताम् अभर्वन् अभर्वः अभर्वतम् अभर्वत अभर्वम् अभर्वाव अभर्वाम। लिङ् भर्वेत् भर्वेतां भर्वेयुः भर्वेः भर्वेदं भर्वेत भर्वेयं भर्वेव भर्वेम। आशिलिङ् भर्व्यात् भर्व्यास्तां भर्व्यासुः भर्व्याः भर्व्यास्तं भर्व्यास्त भर्व्यासं भर्व्यास्व भर्व्यास्म। लुङ् अभर्वीत् अभर्विष्टाम् अभर्विषुः अभर्वीः अभर्विष्टम् अभर्विष्ट अभर्विषम् अभर्विष्व अभर्विष्म। आशिलिङ् अभर्विष्यत् अभर्विष्यताम् अभर्विष्यन् अभर्विष्यः अभर्विष्यतम् अभर्विष्यत अभर्विष्यम् अभर्विष्याव अभर्विष्याम। तदनन्तरम् अग्रे भवति कर्व खर्व गर्वदर्पे इति दर्पार्थे त्रयः धातवः वर्तन्ते। तत्र प्रथमः कर्व इति। कर्वति कर्वतः कर्वन्ति कर्वसि कर्वतः कर्वतः कर्वामि कर्वाव कर्वाम। लिटि चकर्व चकर्वतुः चकर्वतुः चकर्वुः चकर्विथ चकर्वथुः चकर्व चकर्विव चकर्विम। लुट् कर्विता कर्वितारो कर्वितारः कर्वितासि कर्वितास्तः कर्वितास्थ कर्वितास्मि कर्वितास्वः कर्वितास्मः। लृट् कर्विष्यति कर्विष्यतः कर्विष्यन्ति कर्विष्यसि कर्विष्यतः कर्विष्यतः कर्विष्यामि कर्विष्यावः कर्विष्यामः। लोट् कर्वतु कर्वतात् कर्वतां कर्वन्तु कर्व कर्वतात् कर्वतं कर्वत कर्वाणि कर्वाव कर्वाम। लङ् अकर्वत् अकर्वताम् अकर्वन् अकर्वः अकर्वतम् अकर्वत अकर्वम् अकर्वाव अकर्वाम। लिङ् कर्वेत् कर्वेतां कर्वेयुः कर्वेः कर्वेतं कर्वेत कर्वेयं कर्वेव कर्वेम। आशिलिङ् कर्व्यात् कर्व्यास्तां कर्व्यासुः कर्व्याः कर्व्यास्तं कर्व्यास्त कर्व्यासं कर्व्यास्व कर्व्यास्म। लुङ् अकर्वीत् अकर्विष्टाम् अकर्विषुः अकर्वीः अकर्विष्टम् अकर्विष्ट अकर्विषम् अकर्विष्व अकर्विष्म। लृङ् अकर्विष्यत् अकर्विष्यताम् अकर्विष्यन् अकर्विष्यः अकर्विष्यतम् अकर्विष्यत अकर्विष्यम्
अकर्विष्यम् अकर्विष्याव अकर्विष्याम इति लृङि रूपाणि भवन्ति। खर्व इत्यतः आरभ्य अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैरुण्णैर्महर्षिभिर्हरितिमं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरान्। पूर्वार्धे कथितास्तुर्य पञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च भुवादिप्रकरणस्यास्य अस्माकं क्रमे षडधिकशततमः पाठः सम्पन्नताङ्कतः। नमः सर्वेभ्यः श्रोतृभ्यः।